नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी बैजूस् इति प्रमुख भारत शिक्षादाता संघस्य स्थापकं श्री बैजू रवीन्द्रन् महोदयं विरुद्ध्य सिंगपूर् न्यायालयः दण्डः प्रख्यापयति स्म। व्यवहारशाला निर्देशाः अनवरतं लङ्घितवान् इति व्यवहारे एव षण्मासदण्डं सिंगपूर् उच्चन्यायाधीशः श्री बैजू रवीन्द्रन् महोदयं विरुद्ध्य निर्णयम् अकरोत्। बहवः वर्षाः वित्तप्रतिसन्धौ नियमप्रश्ने च परिभ्रमन्तं श्री बैजू रवीन्द्र महोदयम् ईदृशदण्डनिर्णयः पुनरपि प्रश्नाः सृजति। दण्डात् परं न्यायालयव्ययार्थं 90,000 सिंगपूर् डॉलर दण्डरूपेण तेन दातव्यं च। US वित्तदातासङ्घात् निक्षेपरूपेण स्वीकृतस्य 1.2 बिलियन् डॉलर मूल्यस्य ऋणप्रत्यर्पणे व्यवहारः अपि सक्रियरूपेण तं विरुद्ध्य अमेरिका व्यवहारशालायां वर्तते च। महाराष्ट्रराज्ये मुम्बईनगरे उन्मादकवस्तूनां बृहत् सञ्चयं निगृह्य मुम्बै नार्कोटिक् रक्षिपुरुषसङ्घः 45 कोटि मूल्ययुक्तानि 49,300 किलोग्रां कोक्टैल् उन्मादकवस्तूनि एव नार्कोटिक् सङ्घः न्यग्रहीत्। सामूहिक माध्यमद्वारा केंद्र गृहमंत्री श्री अमित शाह एव ट्विटर द्वारा ईदृश वार्ता संवादम् अकरोत्। उन्मादक वस्तु निगृहीतानां NEB संघानां सह स्वस्य अभिनन्दनानि आवेदयति स्म। निगृहीतानां विवरणानि बहिः न दत्तवान्। धन्यवादः।